एकः ग्रामः अस्ति, तस्य ग्रामस्य समीपे एकः मार्गः अस्ति, तस्मिन् मार्गे एकः कृष्णकायः शिलाखंडः अस्ति। कृष्णकायः शिलाखंडः का मतलब कि एक काला पत्थर अस्ति। सः शिलाखंडः मार्ग मध्ये एव अस्ति। बहवः जनाः तस्मिन् मार्गे गमनं कुर्वन्ति, आगमनं कुर्वन्ति। गमनागमन समये सर्वेषां जनानां पादघातः भवति, परंतु सर्वे जनाः स्व मार्गे गच्छन्ति। जिन जिन लोगों को इस कहानी का मजा लेना है वो ले सकते हैं, लेकिन जो स्पोकन संस्कृत व्हाट्सएप कोर्स है बाय हितेश शाक्य, स्पोकन संस्कृत बाय हितेश शाक्य व्हाट्सएप कोर्स है, उसके जो पूर्व स्टूडेंट्स हैं, एग्जिस्टिंग है और जो आने वाले हैं, और जिस कोर्स में अभी 2 नए इंस्ट्रक्टर्स और आ चुके हैं, उस कोर्स में जो एनरोल्ड लोग हैं, उससे संबंधित जो लोग हैं, उनको मेरा ये बहुत ही स्ट्रॉन्ग निवेदन है कि इस पूरी कहानी का एक एक शब्द रूप के साथ, विभक्ति के साथ 100% समझें। कहां पर पादघात लगा हुआ है, कहां पर पादघातम लगा हुआ है, कहां पर भवती है, कहां पर अभवत है, कहां पर कृतवंत है, कहां पर आगतवंत है, कहां पर कर्तनम है, एटसेट्रा एटसेट्रा। सब कुछ पता होना चाहिए अच्छे से। सर्वे जनाः स्व मार्गे गच्छन्ति, परंतु एकदा एक दिवसे तस्मिन् मार्गे एकः साधुः आगतवान् तेन शिलाखंडेन तस्य पादघातः अभवत्। स बहु कष्टम् अनुभूतवान्। सः चिन्तितवान् यत् यथा कष्टम् अहम् अनुभूतवान् तथैव सर्वे जनाः अपि कष्टम् अनुभवन्ति इति चिन्तयित्वा सः बहु प्रयासं कृत्वा तम शिलाखंडम तस्मात् मार्गात् उत्पाट्य, पंचमी विभक्ति लग रही है, तस्मात् मार्गात् उत्पाट्य बहिः क्षिप्तवान्, बाहर फेंक दिया। अनंतरम स्वमार्गे गतवान्। सह शिलाखंडः लुठित्वा एकस्य बिल्ववृक्षस्य मूले, एक सह शिलाखंडः लुठित्वा एकस्य बिल्ववृक्षस्य मूले आगतवान्। बिल्ववृक्ष मतलब कि बेलपत्र का पेड़, जिसके पत्तों से शिव की पूजा होती है। तो सह शिलाखंडः लुठित्वा एकस्य बिल्ववृक्षस्य मूले आगतवान् अपि च तत्र रात्रौ सः स्थिरः अभवत्। प्रातः काले ग्रामस्य केचन जनाः तत्र काष्ठकर्तनार्थं, लकड़ी काटने के लिए काष्ठकर्तनार्थं अरण्यं प्रति समागताः। ते सर्वे जनाः दृष्टवन्तः बिल्ववृक्षस्य मूले एकः कृष्णकायः पाषाणखण्डः अस्ति। ते सर्वे जनाः आश्चर्यचकिताः आनन्दिताः च अभूवन्। ते सर्वे जनाः चिन्तितवन्तः यत् अहो अस्माकं ग्रामस्य अतीव सौभाग्यस्य विषयः, अहो अस्माकं ग्रामस्य अतीव आनन्दस्य विषयः यत् भगवान् शंकरः स्वमेव कैलाशं परित्यज्य शिवलिंग रूपेण अस्माकं ग्रामं प्रति समागतः। भगवान् शंकरः स्वमेव कैलाशं परित्यज्य शिवलिंग रूपेण अस्माकं ग्रामं प्रति समागतः इति चिन्तयित्वा ते सर्वे जनाः स्वग्रामं गत्वा उच्चैः जोर जोर से उक्तवन्तः, आगच्छन्तु आगच्छन्तु आगच्छन्तु, सर्वे जनाः पश्यन्तु यत् अस्माकं ग्रामस्य अतीव सौभाग्यस्य विषयः, अस्माकं ग्रामस्य अतीव आनन्दस्य विषयः यत् भगवान् शंकरः स्वमेव कैलाशं परित्यज्य अस्माकं ग्रामं प्रति शिवलिंग रूपेण समागतः। सर्वे जनाः, बहवः जनाः आगतवन्तः, सर्वे जनाः आगतवन्तः, ते सर्वे जनाः दृष्टवन्तः, ते सर्वे जनाः अतीव आनन्दिताः, ते सर्वे जनाः तस्य शिलाखण्डस्य शिवलिंग रूपेण प्रतिस्थापित कृतवन्तः। अनन्तरं ब्राह्मणाः वेदघोषं कृतवन्तः। सर्वे भक्ताः अपि तत्र हस्ते पूजा सामग्रीं गृहीत्वा आगतवन्तः। अनन्तरं तस्य शिलाखण्डस्य जलेन स्नानं कृतवन्तः। अनन्तरं दुग्धधारया स्नानं कृतवन्तः। अनन्तरं नवनीत लेपनं, नवनीत मतलब कि मक्खन, नवनीत लेपनं कृतवन्तः। अनन्तरं धूप दीप गंध चंदन माल्या द्वारा तस्य षोडश उपचारं पूजां कृतवन्तः। प्रतिदिनं तत्र महोत्सवः प्रचलति, प्रतिदिनं तत्र आनन्दः प्रचलति, प्रतिदिनं वेदघोषः, प्रतिदिनं कीर्तनानि। विभक्ति का ध्यान रखना, पहले जब ब्राह्मण आए थे तो वेद घोषम
और यहां पर प्रतिदिनम वेद घोषः प्रचलति, प्रतिदिनम कीर्तनानि, सः वृक्षः अतीव आनंदेन तिष्ठति, सः शिलाखंडः अपि तत्र अतीव आनंदेन तिष्ठति। ये एक काल्पनिक कथा है, ऐसा कथा एक काल्पनिक कथा। सः शिलाखंडः अतीव आनंदेन तिष्ठति, सः वृक्षः अपि अतीव आनंदेन तिष्ठति। कारणं जनाः अन्येषां वृक्षाणां मूले जलदानं न कृतवन्तः, जनाः अन्येषां वृक्षाणां मूले जलदानं न कृतवन्तः, जनाः अन्येषां वृक्षाणां मूले दुग्धदानं न कृतवन्तः, जनाः अन्येषां वृक्षाणां कर्तनं, जनाः अन्येषां वृक्षाणां कर्तनं कृतवन्तः। परन्तु सः वृक्षः एकः देववृक्षः, तस्य वृक्षस्य एकं पत्रम् अपि न कोऽपि लुनाति स्म। इति कारणेन सः वृक्षः शाखाः प्रशाखाः विस्तार्य एकः महावृक्षः अभवत्। बहुकालः गतः, सः शिलाखण्डः अतीव आनन्देन तिष्ठति, सः शिलाखण्डः अतीव आनन्देन तिष्ठति, सः वृक्षः अपि अतीव आनन्देन तिष्ठति। बहुकालः गतः, परन्तु एक दिवसे एकदा वृक्षस्य शिलाखण्डस्य उभयोः मध्ये, वृक्षस्य शिलाखण्डस्य च उभयोः मध्ये एकः कलहः अभवत्। कलहस्य कारणम् अहङ्कारः। वृक्षः वदति, रे शिलाखण्डः किञ्चित् स्वभूतकालं स्मर्तु भवान्, रे शिलाखण्डः किञ्चित् स्वभूतकालं स्मर्तु भवान्, कुत्र पतित आसीत्, मार्ग मध्ये पतित आसीत्, दूसरी शरीरम् आसीत् भवान्, परन्तु यदा भवान् अत्र मम चरणतले आगतवान्, मम चरणतले शरणं गृहीतवान्, तदा आरभ्य भवतः पूजा प्रचलति। कस्य कारणेन? मम कारणेन। अहं देवरूपेण पूज्ये, कस्य प्रतापेन भवतः पूजा प्रचलति? मम प्रतापेन भवतः पूजा प्रचलति। शिलाखण्डः अपि उक्तवान्, रे वृक्षः किञ्चित् लज्जां कुरु, रे वृक्षः किञ्चित् लज्जां कुरु, इतः पूर्वं भवतः मूले न कोऽपि जलदानं कृतवान्, इतः पूर्वं भवतः मूले न कोऽपि जलदानं कृतवान्, इतः पूर्वं न कोऽपि भवतः मूले दुग्धदानं कृतवान्। जनाः यथा अन्य वृक्षाः सन्ति, यथा अन्य वृक्षाः सन्ति तथैव भवतः स्थितिः अपि आसीत् इतः पूर्वं, परन्तु यदा अहम् अत्र आगतवान्, अहं देवरूपेण पूज्ये, इति कारणेन जनाः भवन्तम् अपि देवरूपेण पूजयन्ति, इति कारणेन मम प्रतापेन जनाः भवन्तम् अपि देवरूपेण पूजयन्ति। कस्य कारणेन? मम कारणेन। जनाः मम शिरसि यत् जलस्य धारां, दुग्धस्य धारां च प्रवाहयन्ति, तत् किम् अहं पिबामि किम् तत्? अरे भवान् पिबति, भवान् जलं पिबति, भवान् दुग्धं पिबति, तत् सर्वं भवान् पिबति। अरे भवान् आनन्देन तिष्ठति। कस्य कारणेन? मम कारणेन भवतः पूजा प्रचलति। वृक्षः वदति, रे शिलाखण्डः मम कारणेन भवतः पूजा प्रचलति, शिलाखण्डः वदति, रे वृक्षः मम कारणेन भवतः पूजा प्रचलति। इति कारणेन तत् कलह एकः महाकलह अभवत्। अन्ते निर्णयः गृहीतः, विच्छेदः। इतः परं सह मिलित्वा न तिष्ठावः, इतः परं विच्छेदं कुर्वः इति चिन्तयित्वा सः शिलाखण्डः तस्य वृक्षस्य मूलं परित्यज्य अन्यत्र लुठित्वा नद्या तीरे बालुकाशय्यायाम् आगतवान्। प्रातः काले तत्र ग्रामस्य जनाः हस्ते पूजा सामग्रीं गृहीत्वा तत्र आगतवन्तः। ते सर्वे जनाः दृष्टवन्तः, अहो
देववृक्षः अस्ति परंतु देवः नास्ति। देववृक्षः अस्ति देवः नास्ति। देवः कुत्र गतवान्, देवः कुत्र गतवान् इति चिन्तयित्वा सर्वे जनाः सर्वत्र अन्वेषणं कृतवन्तः, परन्तु देवः कुत्रापि न मिलितवान्। अतः सर्वे जनाः अति दुःखिताः अभूवन्। अनन्तरं सर्वे जनाः स्वगृहं प्रति निवृत्ताः। परन्तु ग्रामस्य केचन लोभिनः युवकाः चिन्तितवन्तः, ग्रामस्य केचन लोभिनः युवकाः चिन्तितवन्तः यत् यदि देवः नास्ति तर्हि देववृक्षस्य कोऽपि महिमा अस्ति वा? यदि देवः नास्ति तर्हि देववृक्षस्य कोऽपि महिमा अस्ति वा? नास्ति। तर्हि आगच्छन्तु आगच्छन्तु एतस्य वृक्षस्य कर्तनं करिष्यामः। आगच्छन्तु एतस्य वृक्षस्य कर्तनं करिष्यामः। सः वृक्षः बहु दीर्घकालतः जलं पीतवान्, सः वृक्षः बहु दीर्घकालतः दुग्धं पीतवान् इति कारणेन सः वृक्षः शाखाः प्रशाखाः विस्तार्य एकः महावृक्षः आसीत्। अस्माकम् अधिकाधिकं काष्ठप्राप्तिः भविष्यति इति चिन्तयित्वा ते सर्वे जनाः हस्ते कुठारादिकं गृहीत्वा तस्य वृक्षस्य कर्तनं कृतवन्तः। अपि च तस्य वृक्षस्य शाखाः प्रशाखाः सर्वं छिन्नवन्तः। सः वृक्षः मुण्डितः अभवत्। सः वृक्षः बहु रोदनं कृतवान्, सः वृक्षः बहु रोदनं कृतवान्, परन्तु तस्य वृक्षस्य रोदनं न कोऽपि श्रुतवान्। इदानीं सः शिलाखण्डः तत्र नद्यातीरे बालुकाशय्यायां पतितः आसीत्। तस्य उपरि यदा बालसूर्यस्य किरणः पतति स्म, तस्य उपरि यदा प्रातःकाले बालसूर्यस्य किरणः पतति स्म, तदा तस्य शरीरात् ज्योतिः निस्सरति स्म। कारणं बहुकालतः जलेन स्नानं बहुकालतः दुग्धेन स्नानम् इति कारणेन तस्य शरीरं बहु सुन्दरम् आसीत्। इति कारणेन तस्य शरीरं बहु सुन्दरम् आसीत्। परन्तु एक दिवसे तत्र एकः चर्मकारः नदी पारं करोति स्म। चर्मकार मतलब कि जो चमड़े का काम करता है, जूते चप्पल में कील वगैरह लगाता है। एकः चर्मकारः तत्र नदी पारं करोति स्म। सः दृष्टवान् अपि च बहु आनन्दम् आश्चर्यं च प्राप्तवान्। सः दृष्टवान् अपि च आश्चर्यम् आनन्दं च प्राप्तवान्। यहां पर एक विभक्ति का ख्याल रखना। सः दृष्टवान् अपि च आश्चर्यम् आनन्दं च प्राप्तवान्। सः चिन्तितवान् यत् नद्यातीरे एकः मणिः पतितः अस्ति। नद्यातीरे एकः मणिः पतितः अस्ति इति चिन्तयित्वा सः शनैः तस्य शिलाखण्डस्य समीपं गतवान्। अनन्तरं तं शिलाखण्डं स्वहस्ते गृहीतवान्। अनन्तरं दृष्टवान्, अहो एषा एकः मणि नास्ति, परन्तु बहु उत्तम शिलाखण्डः अस्ति। तं शिलाखण्डं सः स्वकार्यालयं नीतवान्। आप जानते हैं कि जो इस तरह का चमड़े का काम करता है, उस चर्मकार के पास एक इस प्रकार का पत्थर होता है जिसके ऊपर वो सामान रख के ठोकता है। कुछ जूते चप्पल का सामान जो भी चमड़े का बना होता है उसको रखकर ठोकता है। तो भवन्तः जानन्ति चर्मकारस्य समीपे एकः शिलाखण्डः भवति। तस्य उपरि सः पादत्राणं स्थापयित्वा किलकसन्धानं करोति। परन्तु एतादृश शिलाखण्डः तस्य चर्मकारस्य समीपे न आसीत्। इस प्रकार का जो शिलाखंड है वो उस चर्मकार के पास नहीं था, इसीलिए वो उसको अपने कार्यालय में लेकर आ गया। अनंतरम तम शिलाखंडम
स्वकार्यालये स्थापयित्वा तस्य उपरि गमनागमनं कुर्वतां जनानां पादत्राणं स्थापयित्वा किलकसन्धानं कृतवान्। वार्ता समाप्ता।